ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् एकादशं दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तम् भवतो निकेतम् मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषाम् च चित्ते पदमापकोपः सर्वम् भवत्प्रेरणयैव भूमन् वैकुण्ठलोकान्मुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिम् भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षः खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषाण्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भगवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्भाद्दिनदन् गदावान् ततो जलेशात् सदृशं भवन्तम् निशम्य बभ्राम गवेषयंस्त्वाम् भक्तैकदृश्यस्य कृपानिधे त्वम् निरुन्धिरोगान्मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।